श्रीगणेशाय नमः। अथ श्री कृष्णाष्टोत्तरशतनाम स्तोत्रम् विनियोगः। ॐ अस्य श्री कृष्णाष्टोत्तरशतनाम स्तोत्रस्य श्रीशेषऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णो देवता, श्रीकृष्णप्रीत्यर्थे श्रीकृष्णाष्टोत्तरशतनाम जपे विनियोगः। श्रीशेष उवाच। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभित्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाच्चलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणिर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत् विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताभीन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभित्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाच्चलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः। मधुहा मथुरानाथो द्वारकानायको बली। वृन्दावनान्तसञ्चारी तुलसीदामभूषणः। स्यमन्तकमणिर्हर्ता नरनारायणात्मकः। कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः। मुष्टिकासुरचाणूर महायुद्धविशारदः। संसारवैरीकंसारिर्मुरारिर्नरकान्तकः। अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः। शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत्। विदुराक्रूरवरदो विश्वरूपप्रदर्शकः। सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी। सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः। जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः। वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत्। युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः। पार्थसारथिरव्यक्तो गीतामृतमहोदधिः। कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः। दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगाशनवाहनः। जलक्रीडासमासक्त गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा। स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम्। अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं। दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां। धनावहं दरिद्राणां जयेच्छूनां जयावहं। शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं। वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां। समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापभयापहं। कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने। नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशम्। सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान्। निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः। वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः। श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः। चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः। देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः। यमुनावेगसंहारी बलभद्रप्रियानुजः। पूतनाजीवितहरः शकटासुरभञ्जनः। नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः। नवनीतनवाहारी मुचुकुन्दप्रसादकः। षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः। शुकवागमृताब्धीन्दुर्गोविन्दो गोविदाम्पतिः। वत्सपालनसञ्चारी धेनुकासुरभञ्जनः। तृणीकृततृणावर्तो यमलार्जुनभञ्जनः। उत्तालतालभित्ता च तमालश्यामलाकृतिः। गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः। इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः। वनमाली पीतवासाः पारिजातापहारकः। गोवर्धनाच्चलोद्धरता गोपालः सर्वपालकः। अजो निरञ्जनः काम जनकः कञ्जलोचनः। मधुहा मथुरानाथो द्वारकानायको बली। वृन्दावनान्तसञ्चारी तुलसीदामभूषणः। स्यमन्तकमणिर्हर्ता नरनारायणात्मकः। कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः। मुष्टिकासुरचाणूर महायुद्धविशारदः। संसारवैरीकंसारिर्मुरारिर्नरकान्तकः। अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः। शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत्। विदुराक्रूरवरदो विश्वरूपप्रदर्शकः। सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी। सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः। जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः। वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत्। युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः। पार्थसारथिरव्यक्तो गीतामृतमहोदधिः। कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः। दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगाशनवाहनः। जलक्रीडासमासक्त गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा। स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम्। अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशम् सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभित्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाच्चलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणिर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत्। विदुराक्रूरवरदो विश्वरूपप्रदर्शकः। सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी। सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः। जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः। वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत्। युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः। पार्थसारथिरव्यक्तो गीतामृतमहोदधिः। कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः। दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगासनवाहनः। जलक्रीडासमासक्त गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा। स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं। दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां धनावहं दरिद्राणां जयेच्छूनां जयावहं। शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं। वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां। समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापभयापहं। कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने। नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं। सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान्। निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः। वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः। श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः। चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः। देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः। यमुनावेगसंहारी बलभद्रप्रियानुजः। पूतनाजीवितहरः शकटासुरभञ्जनः। नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः। नवनीतनवाहारी मुचुकुन्दप्रसादकः। षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः। शुकवागमृताभीन्दुर्। गोविन्दो गोविदाम्पतिः। वत्सपालनसञ्चारी धेनुकासुरभञ्जनः। तृणीकृततृणावर्तो यमलार्जुनभञ्जनः। उत्तालतालभित्ता च तमालश्यामलाकृतिः। गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः। इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः। वनमाली पीतवासाः पारिजातापहारकः। गोवर्धनाच्चलोद्धर्ता गोपालः सर्वपालकः। अजो निरञ्जनः काम जनकः कञ्जलोचनः। मधुहा मथुरानाथो द्वारकानायको बली। वृन्दावनान्तसञ्चारी तुलसीदामभूषणः। स्यमन्तकमणिर्हर्ता नरनारायणात्मकः। कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः। मुष्टिकासुरचाणूर महायुद्धविशारदः। संसारवैरीकंसारिर्मुरारिर्नरकान्तकः। अनादिर्ब्रह्मचारी च कृष्णाभ्यसनकर्षकः। शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत्। विदुराक्रूरवरदो विश्वरूपप्रदर्शकः। सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी। सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः। जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः। वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत्। युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः। पार्थसारथिरव्यक्तो गीतामृतमहोदधिः। कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः। दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगाशनवाहनः। जलक्रीडासमासक्त गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा। स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम्। अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं। दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां। धनावहं दरिद्राणां जयेच्छूनां जयावहं। शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं। वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां। समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं। भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभित्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाच्चलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणिर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत् विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत् युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता। दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगासनवाहनः। जलक्रीडासमासक्त गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा। स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं। दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां धनावहं दरिद्राणां जयेच्छूनां जयावहं। शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं। वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां। समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापभयापहम्। कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने। नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशम्। सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान्। निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः। वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः। श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः। चतुर्भुजात्तचक्रासि गदाशङ्खाम्बुजायुधः। देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः। यमुनावेगसंहारी बलभद्रप्रियानुजः। पूतनाजीवितहरः शकटासुरभञ्जनः। नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः। नवनीतनवाहारी मुचुकुन्दप्रसादकः। षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः। शुकवागमृताब्धीन्दुर्गोविन्दो गोविदाम्पतिः। वत्सपालनसञ्चारी धेनुकासुरभञ्जनः। तृणीकृततृणावर्तो यमलार्जुनभञ्जनः। उत्तालतालभित्ता च तमालश्यामलाकृतिः। गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः। इलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वहः। वनमाली पीतवासाः पारिजातापहारकः। गोवर्धनाच्चलोद्धर्ता गोपालः सर्वपालकः। अजो निरञ्जनः काम जनकः कञ्जलोचनः। मधुहा मथुरानाथो द्वारकानायको बली। वृन्दावनान्तसञ्चारी तुलसीदामभूषणः। स्यमन्तकमणिर्हर्ता नरनारायणात्मकः। कुब्जाकृष्णाम्बरधरो मायी परमपुरुषः। मुष्टिकासुरचाणूर महायुद्धविशारदः। संसारवैरीकंसारिर्मुरारिर्नरकान्तकः। अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्षकः। शिशुपालशिरच्छेता दुर्योधनकुलान्तकृत्। विदुराक्रूरवरदो विश्वरूपप्रदर्शकः। सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी। सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः। जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः। वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत्। युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः। पार्थसारथिरव्यक्तो गीतामृतमहोदधिः। कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः। दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः। नारायणः परं ब्रह्म पन्नगाशनवाहनः। जलक्रीडासमासक्त गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा। स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा। कृष्णनामामृतं नाम परमानन्ददायकम्। अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं। दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि। पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत्। पुत्रप्रदमपुत्राणाम् अगतीनां गतिप्रदां। धनावहं दरिद्राणां जयेच्छूनां जयावहं। शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं। वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदां। समस्तं कामदं सद्यः कोटिजन्माघनाशनम्। अन्ते कृष्णस्मरणदं भवतापभयापहं। कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने। नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं। सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान्। निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्।